नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं गद्यकाव्यस्य नवमभागस्य विषये आलोचनां कुर्मः। एतस्य नवमभागस्य विषयस्य नाम भवति मंदारमंजरी विश्वेश्वरपाण्डेयः। तर्हि आयान्तु विषयारम्भं कुर्मः। मंदारमंजरी गद्यकाव्यं भवति। मंदारमंजरी गद्यकाव्यस्य रचयिता विश्वेश्वरपाण्डेयः अस्ति। मंदारमंजरी गद्यकाव्यं दशकुमारचरितस्य गद्यकाव्यात् परं विश्वेश्वरपाण्डेयः अरचयत्। विश्वेश्वरपाण्डेयः कर्तृपुरस्य कुर्माचलस्थस्य अलमोड़ा इत्युक्ते अलमोहा प्रदेशस्य पाटियाग्रामे जन्मग्रहणम् अकरोत्। विश्वेश्वरपण्डितस्य पितुः नाम लक्ष्मीधर भारद्वाजः आसीत्। विश्वेश्वरपाण्डेयस्य गोत्रस्य नाम भारद्वाजः अभवत्। विश्वेश्वरपाण्डेयस्य इमे एव ग्रन्थाः प्रकाशिताः आसन्। ते च ग्रन्थाः इत्थं भवन्ति यथा नंबर 1 व्याकरणसिद्धान्तसुधानिधिः, नंबर 2 अलंकारकौस्तुभः, नंबर 3 रसचंद्रिका, नंबर 4 आर्या सप्तशती, नंबर 5 अलंकार प्रदीपः, नंबर 6 अलंकार मुक्तावली, नंबर 7 कवींद्र कर्णाभरणम, नंबर 8 रोमबलि शतकम, नंबर 9 मंदारमंजरी इति। विश्वेश्वरपाण्डेयः वैयाकरण सिद्धांत सुधानिधौ एतान् एव व्याकरण ग्रन्थान् अस्मरत्। ते च ग्रन्थाः इत्थं भवन्ति यथा नंबर 1 प्रौढमनोरमा भट्टोजिदीक्षितस्य, नंबर 2 शब्दकौस्तुभ भट्टोजिदीक्षितस्य। यदि भट्टोजिदीक्षितस्य ग्रन्थं प्रौढमनोरमाम् अयं विश्वेश्वरपाण्डेयः अस्मरत्, तर्हि भट्टोजिदीक्षितात् परम् अयं विश्वेश्वरपाण्डेयः समभूत् इति परिज्ञायते। विश्वेश्वरपाण्डेयस्य पुत्रस्य नाम जयकृष्णः आसीत्। विश्वेश्वरपाण्डेयः रसमंजरी टीकायाः अन्ते निजात्मजस्य जयकृष्णस्य विषये एवं उल्लिलेख यथा दिग्गुणर्तु शशकांचन युक्ते सालवाहनके जयकृष्णः श्रावणी यसितः पक्ष्यदशम्यां निर्मिते पीतरी मां बिलीलेख।
विश्वेश्वर पाण्डेयस्य कालः 1668 तः 1773 क्रिस्ताब्दे भवति। विश्वेश्वर पाण्डेयः स्वकालस्य विषये कवीन्द्र करुणाभरण इत्याख्यस्य ग्रन्थस्य पात्रसूच्याम् एवम् अवदत्। विश्वेश्वर पाण्डेयः दशम वयसि ग्रंथरचना कार्यम् आरब्धवान्। मंदारमंजरी गद्यकाव्ये कुसुमपुरस्य वर्णना विशेषेण कृता अस्ति। मंदारमंजर्यां कुसुमपुरस्य राजा राजशेखरः आसीत्। मंदारमंजर्यां राजशेखरपुत्रस्य नाम चंद्रभानुमंदारः भवति। मंदारमंजरी गद्यकाव्ये चित्रभानुमंदारमंजर्योः प्रेमकथा आलोचिता अस्ति। मंदारमंजरी गद्यकाव्ये इमे एव विषयाः वर्णिताः सन्ति। ते च विषयाः इत्थं भवन्ति यथा नंबर 1 कुसुमपुर वर्णनम, नंबर 2 नायक नृप वर्णनम, नंबर 3 शासन सौभाग्य वर्णनम, नंबर 4 प्रताप वर्णनम, नंबर 5 कुमार शिक्षा वर्णनम। अत्र कुमार शिक्षा इत्युक्ते चित्रभानु कुमारस्य शिक्षा अत्र वर्णिता अस्ति। नंबर 6 मंदारमंजरी समागम वर्णनम। कविः एतावत् पर्यन्तम् एतान् एव सर्वान् विषयान् वर्णयामास। मंदारमंजरी गद्यकाव्यम् अपूर्ण गद्यकाव्यं भवति। यतोहि मंदारमंजरी गद्यकाव्यस्य यः कर्ता अस्ति विश्वेश्वर पाण्डेयः सः मरणं प्राप्तवान्। तस्मादेव कारणात् इयं मंदारमंजरी अपूर्णा अस्ति। मंदारमंजर्याः प्रसिद्धा या टीका अस्ति तस्याः टीकायाः नाम कुसुमाटीका भवति। मंदारमंजर्याः कुसुमाटीकां तारादत्तपन्थः अरचयत्। मंदारमंजरी गद्यकाव्यं बाणभट्टस्य कादम्बरी विषयशैलीं अनुकरोति अनुसरति च। मंदारमंजर्यां नगरवर्णन कादम्बर्याम् उज्जयिनी नगरीया वर्णनया सह साम्यत्वम् एति। मंदारमंजर्याः वर्णना कादम्बर्याः ग्रंथस्य वर्णनया प्रभाविता अस्ति। कथान्तरे उपकथायाः समावेशः मंदारमंजर्याम् एव कृतः। न केवलं मंदारमंजर्यां कथाभ्यन्तरे उपकथायाः समावेशः एतस्यां मंदारमंजर्यां कृतः, अपितु मंदारमंजर्याः प्रागेव यदेव गद्यकाव्यं रचितम् आसीत् कादम्बरी गद्यकाव्यं तस्यां कादम्बर्याम् अपि कथाभ्यन्तरे उपकथायाः वर्णना कृता आसीत्। मंदारमंजर्यां
इमे एव अलङ्काराः आलोचिताः सन्ति ते च अलङ्काराः इत्थं भवन्ति यथा नंबर 1 श्लेषालङ्कारः, नंबर 2 रूपकालङ्कारः, नंबर 3 उत्प्रेक्ष्यालङ्कारः, नंबर 4 विरोधाभासालङ्कारः, नंबर 5 परिसंख्यालङ्कारः। एते एव अलङ्काराः मन्दारमञ्जर्याम् आलोचिताः सन्ति। इमे सर्वे अलङ्काराः अपि कादम्बर्याम् आलोचिताः अभूवन्। कवेः मरणात् अतिरिच्य इतोपि कानिचन कारणानि मन्दारमञ्जर्याः अपूर्णस्य कारणानि भवन्ति। तानि कारणानि इमानि भवन्ति यथा नंबर 1 कलापक्षस्य प्राधान्यम्, नंबर 2 पाण्डित्य प्रदर्शनम्, अनन्तरं नंबर 3 कथा प्रवाहस्य अभावः, नंबर 4 भावपक्षस्य न्यूनता, नंबर 5 रूढेः आश्रयणात्, नंबर 6 व्यवहारस्य न्यूनता, नंबर 7 रसपोषणस्य अभावः, नंबर 8 कवेः अपूर्णाभिलाषा, नंबर 9 प्रयोजन शून्यता, नंबर 10 अनाकर्षक वर्णना चातुरी, नंबर 11 विवाहात् परं वर्णनायाः अभावः, नंबर 12 पुत्र प्राप्तिः विषयाभावः, नंबर 13 अन्यवस्थायाः वर्णनाभावः। तस्मादेव कारणात् ग्रन्थोऽयम् अपूर्णः भवति। मन्दारमञ्जर्याः नायकः चित्रभानुः अस्ति। मन्दारमञ्जर्याः नायिका मञ्जरी भवति। मन्दारमञ्जर्याः अङ्गीरसः इत्युक्ते प्रधानरसः शृङ्गाररसः भवति। मन्दारमञ्जर्यां कैशिकी वृत्तिः प्रधाना भवति। मन्दारमञ्जर्यां गौडीरीति मुख्या भवति। मन्दारमञ्जर्याम् इदानीं द्वौ भागौ वर्तेते। तौ द्वौ भागौ इत्थं भवतः पूर्वभागः उत्तरभागः इति। मन्दारमञ्जर्याः पूर्वभागं विश्वेश्वरपाण्डेयः अरचयत्। मन्दारमञ्जर्याः उत्तरभागं विश्वेश्वरपाण्डेयस्य कोऽपि शिष्यः लिखितवान्। गद्यकाव्यस्य कथाकोटौ इयं मन्दारमञ्जरी अन्तर्भवति। अद्य एतावत्पर्यन्तं नवमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः दशमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।